नमस्कारः। ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। अहं डॉक्टर दिनकर मराठे। अहं महाराष्ट्रस्य कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य वेदांगज्योतिषविभागे सहायक प्राध्यापकरूपेण कार्यरतः अस्मि। अद्य वयं दशाविचारम् आयुर्दायविचारञ्च पठामः। दशाविचारे मुख्यतया विंशोत्तरी दशानयन प्रकारः, भुक्तभोग्य दशानयन प्रकारः, अंतर्दशानयन प्रकारस्य चर्चाम् अस्मिन् पाठे वयं कुर्मः। तथैव आयुर्दाय विचारे पूर्णायुर्योगानां विषये चर्चां कुर्मः। मध्यायुर्योगानाम् अल्पायुर्योगानां विषये च विस्तरेण चर्चामत्र कुर्मः। ज्योतिषशास्त्रे दशाविचारः अत्यन्तं महत्त्वं भजते। दशाः बह्व्यः वर्तन्ते, बहुप्रकारकाः दशाः सन्ति। तासु विंशोत्तरी दशा अत्यन्तं सरला प्रसिद्धा च वर्तते। उक्तञ्चास्ति पराशरेण दशा विंशोत्तरी चात्र ग्राह्या नाष्टोत्तरी मता इति। इत्युक्ते कलौ विंशोत्तरी स्मृता इति तैः उक्तं वर्तते। अतः विंशोत्तरी दशायाः एव विशेषेण ग्रन्थेऽस्मिन् चर्चा कृता वर्तते। दशायाः बहु महत्त्वं विद्यते फलकथने। किमर्थमित्युक्ते दशायां फलपाककालः निश्चितः भवति प्रत्येकं ग्रहस्य। यदि कश्चित् ग्रहः जातके राजयोगकारकः भवति चेदपि यदि तस्य ग्रहस्य दशा 80 वयसि यदि आगच्छति तर्हि सः राजयोगं प्राप्तुं न शक्नोति। अतः फलपाककालस्य चिन्तनम् अवश्यम् अस्माभिः कर्तव्यं। तत्र फलकथनावसरे कः ग्रहः योगकारकः, तस्य कदा दशा अस्ति इति अवश्यम् अस्माभिः ज्ञातव्यं भवति। यः ग्रहः राजयोगकारकः वर्तते जातके, तस्य दशा यदि बाल्ये एव भवति तर्हि कदाचित् सोपि सम्यक् फलं प्रदातुं न शक्नुयात्। एवं वार्धक्ये अपि योगस्य स्थितिः भवति चेदपि फलं प्राप्तुं न शक्नुयात्। अतः दशायाः विचारः अवश्यं कर्तव्यः। तस्मिन् विषये विस्तरेण अत्र पठामः। एवमेव द्वितीयः विचारः वर्तते अस्मिन् पाठे आयुर्दायविचारः। उक्तञ्च पूर्वमायुः परीक्षेत पश्चात् लक्षणमादिशेत् अनायुषान्तु मर्त्यानां लक्षणैः किं प्रयोजनम् इति। आचार्यैः कथ्यते पूर्वम् आयुषः निर्णयः कार्यः देवज्ञेन, तत्पश्चात् अन्यानि राजयोगादिलक्षणानि कथनीयानि इति। किमर्थमिति चेत् यदि तस्य जातकस्य आयुः एव नास्ति, तस्मिन् जातके आयुर्योगाः उत्तम आयुर्योगाः एव न सन्ति, अल्पायुर्योगः यदि अस्ति तर्हि राजयोगादि फलकथनेन किं प्रयोजनम् इति तस्य श्लोकस्य आशयः। एतत् सर्वं विस्तरेण अस्मिन् पाठे वयं पठामः। तत्रादौ विंशोत्तरी दशा विषये पठामः। दशा चान्तर्दशा चैव विदशोपदशा तथा प्राणाख्या च फलं तासां वदेत् शास्त्रानुसारतः। महादशा, अंतर्दशा, विदशा अर्थात् प्रत्यंतर्दशा, उपदशा, प्राणदशा इत्येताः पञ्चदशाः भवन्ति इति। एतासां फलं शास्त्रानुगुणम् अस्माभिः वक्तव्यम्। महादशायाः ज्ञानप्रकारः अधुना निरूप्यते। तत्र जन्मलग्नप्रदीपाख्ये ग्रन्थे महादशाज्ञानप्रकारः इत्थं निरूपितः वर्तते। स्युः कृत्तिकादि नवकत्रिकभेरवीन्दुः भौमागु जीव शनिविच्छिखिभार्गवाणां षड्दिङ् नगेभविधुभूप नवेन्दुशैल भूभूधरा नखमिताः क्रमतो दशाब्दाः इति। कृत्तिकां समारभ्य नवनवनक्षत्राणां त्रिरावृत्तिं विधाय क्रमेण सूर्यः, चन्द्रः, कुजः, राहुः, गुरुः, शनिः, बुधः, केतुः तथा शुक्रः इत्येतेषां महादशा वर्षादि क्रमशः
षट् दश सप्त अष्टादश षोडश ऊनविंशतिः सप्तदश सप्तविंशति इत्येवं प्रकारेण ज्ञेयम्। आनुपूर्व्यामनुसारं सूर्यादिनवग्रहाणां क्रमशः कृत्तिकादितः नक्षत्राणाम् आवृत्तित्रयं भवति। जन्मनक्षत्रं यस्मिन् ग्रहे लभ्यते तस्य ग्रहस्य जन्मकाले दशा भवति, ततः क्रमशः अन्येषां ग्रहाणां दशाः भवन्ति। विंशोत्तरी दशाचक्रम् अत्र फलके प्रदर्शितमस्ति, तद् अवलोकनीयम्। अत्र पश्यन्तु, प्रथमपङ्क्तौ नक्षत्राणां कथं स्थितिः इति दर्शितं, द्वितीयपङ्क्तौ कस्य ग्रहस्य दशा भवति इति तत्र दर्शितं वर्तते, तृतीयपङ्क्तौ कस्य ग्रहस्य कति वर्षाणि दशा भवति इति अत्र दर्शितं वर्तते। सम्यक् फलकम् अवलोकनीयम्। अत्र कृत्तिका, उत्तरफाल्गुनी, उत्तराषाढा नक्षत्रे यदि जन्म भवति तर्हि आदौ सूर्यस्य दशा भवति इति ज्ञेयं। रोहिणी, हस्त, श्रवणनक्षत्रे जन्म भवति तर्हि आदौ चन्द्रदशा भवति इति ज्ञेयं। मृगशिरानक्षत्रे, चित्रानक्षत्रे, धनिष्ठानक्षत्रे वा जन्म भवति चेत् तर्हि भौमदशा आदौ भवति, आरम्भे भौमदशा भवति इति ज्ञेयम्। आर्द्रा, स्वाति, शतभिषा जन्म भवति चेत् राहुदशा आदौ भवति इति। पुनः पुनर्वसु, विशाखा, पूर्वाभाद्रा नक्षत्रे जन्म भवति चेत् गुरोहदशा आदौ भवति इति। पुष्य, अनुराधा, उत्तरभाद्रा नक्षत्रे जन्म भवति चेत् शनेः दशा आदौ भवति इति। आश्लेषा, ज्येष्ठा, रेवती नक्षत्रे जन्म भवति चेत् बुधस्य दशा आदौ ज्ञेया। मघा, मूल, अश्विनी नक्षत्रे यदि जन्म भवति तर्हि केतुदशा आदौ भवति इति ज्ञेयम्। पूर्वफाल्गुनी, पूर्वाषाढा, भरणी नक्षत्रे जन्म भवति चेत् शुक्रस्य दशा भवति इति अस्माभिः ज्ञेयं। विंशोत्तरी दशा प्रकारेण एवं ज्ञातव्यं भवति। अत्र पुनः उक्तग्रहस्य दशा कियद्वर्षपर्यन्तं भवति, अत्र भुक्तं किं, भोग्यं किम् इत्यादि अग्रे पश्यामः। दशायाः भुक्तभोग्यानेन विधिं कथयति आचार्यः। भयातमानेन हता दशाब्दा भभोगमानेन हृताः फलं स्यात्, समाधिकं भुक्तमनेन हीना दशामितिर्भोग्यमिति स्फुटा स्यात्, ततः प्रभृत्यैव दशाफलानि प्रकल्पनीयानि बुधिर्ग्रहाणाम् इति। दशावर्षस्य फलात्मकभयातेन गुणनं कर्तव्यं। तस्यां लब्धसंख्यायां फलात्मकभभोगेन भागं कुर्वीत, लब्धिः वर्षं भवति। पुनः शेषं 12 गुणं कृत्वा फलात्मकभभोगेन भागं कुर्वीत, भागफलं मासः भवति। पुनः शेषं 30 गुणं कृत्वा तदभाजकेन भागफलं घटी भवति। शेषं 60 गुणं कृत्वा तदभाजकेन भागफलं कला भवति। इत्थं पञ्चलब्धिमादाय अग्रे जन्मभावात् शेषं परित्यजेत्। अत एव आचार्येण लिखितं शेषादर्कगुणाः मासाः, शेषत्रिंशत् गुणं दिवा, शेषात् 60 गुणा नाड्यः, शेषात् 60 गुणाः फलाः इति। इत्थं वर्षमासदिननाडि फलाः भवन्ति। दशावर्षेभ्यः एतान् हरेत्, शेषाः भोग्यवर्षादयः भवन्ति। दशावर्षेभ्यः एतेषां हरणं कुर्मः चेत् शेषाः भोग्यवर्षादयः भवन्ति इति अत्र आचार्यस्य आशयः। दशायाः भोग्यानेन विधिः कथम् इति अधुना निरूप्यते। भयातघट्यून भभोगमानं स्वैर्दशाब्दैर्गुणितं विभक्तं, भभोगमानेन फलं भवेद्यत् तदेव भोग्याः शरदो दशायाः इति। भयातं भभोगात् आहत्य शेषं फलात्मकं कुर्वीत। दशावर्षेण गुणीकृत्वा फलात्मकभभोगेन तस्य विभाजनं कुर्यात्, लब्धिदशाः भोग्यवर्षादिकं भवति इति आचार्येण अत्र प्रतिपाद्यते। दशायाः भुक्तभोग्यानयने इतोपि किञ्चित् विवरणं प्रदेयमस्ति। यदि भयातः शून्यसमः तर्हि सम्पूर्णम् अभीष्टग्रहस्य दशामानं भोग्यं भवति। यदा भयातः भभोगतुल्यः
तदा अभीष्टग्रहस्य दशामानं कृत्स्नं भुक्तं भवति। यतः यथा यथा भयातः वर्धते तथा तथा ग्रहदशामानमपि क्षीयते। अतः जन्मकालपर्यन्तम् अभीष्टग्रहस्य कियद्वर्षाणि भुक्तानि इति ज्ञातुं त्रैराशिकं क्रियते। यदि भभोगमाने अभीष्टग्रहस्य पूर्णदशावर्षाणि लभ्यन्ते तर्हि भयातमाने किम् इति चेत् भुक्तवर्षाणि इति उत्तरम्। अतः फलात्मकं भयातं ग्रहदशागुणितं फलात्मकात् भभोगात् भक्तं लब्धिः अभीष्टग्रहस्य गतवर्षाणि भवन्ति इति अत्र ज्ञेयम्। अत्र फलके दशायाः भुक्तवर्षानेन विधेः तत्र उदाहरणं दर्शितं वर्तते। तस्य सम्यक् अभ्यासः भवद्भिः विधेयः, तदानीमेव एतद् ज्ञातुं भवन्तः प्रभवन्ति। केवलं दर्शनेन अस्य ज्ञानं न भवति, तत्र पुस्तके अस्य अभ्यासः सम्यक् करणीयः भवति। तदनन्तरं महादशालेखनक्रमश्च विस्तरेण अत्र फलके दर्शितः, तदपि सम्यक् दृष्ट्वा ज्ञेयम्। अधुना स्पष्टचन्द्रात् भुक्तभोग्यानेन विधिः कथमिति कथ्यते। स्फुटेन्दोः कलाद्यं विभक्तं खखेभैः फलं भानि दास्रादिकानि स्युरेवं दशाब्दैर्हतं शेषकं खाम्रनागैः हतं स्यात् समाद्यं दशाभुक्तमानम् इति। पुनश्च ततस्तद्विशोध्यं दशावर्षमध्येव शिष्टं भवेद् भोग्यमानं दशायाः फलं पूर्ववत्तस्य कल्प्यं सुसद्भिः महद्भिस्तया काशिकायां वसद्भिः इति। अस्य अयमर्थः राश्यादिस्पष्टचन्द्रस्य कलां निर्माय 800 भागः करणीयः। लब्धिः गतनक्षत्रस्य संख्या भवति। सम्प्रति वर्तमाननक्षत्रानुसारं या दशा तस्याः शेषकलया गुणं कृत्वा 800 संख्यया भागेन लब्धिदशायाः भुक्तमानं भवति। तं मानं दशावर्षोदाहरणेन शेषभोग्यवर्षादयः भवन्ति। प्रकारान्तरेण भागपूर्वशशि व्याहतः खाब्दिहृत् तत्फलं यातनक्षत्रसंख्या भवेत्। शेषकं स्वेर्दशाब्देर्गुणं भाजितं शून्यवेदैर्दशा भुक्तमानं भवेत्। तत्परं पूर्ववद् भोग्यमानं तथा कल्पनीयं फलं जातकज्ञैः सदा इति। अत्र अयमाशयः अंशादिस्पष्टचन्द्रं त्रिसंख्यया गुणनं कृत्वा 40 संख्यया भागं कुर्वीत तल्लब्धिः नक्षत्रसंख्या भवति। शेषांशादीन् दशावर्षेण संगुण्य 40 संख्यया भागमाहरेत् तदा लब्धिः भुक्तवर्षादयः भवन्ति। तदनुपूर्ववद् भोग्यं कल्पयेत्। अधुना अंशादिनक्षत्रशेषात् दशाभोग्यानेन विधिः कथमिति पश्यामः। भागादिकं वा किल यद्भशेषं त्रिघ्नेर्दशाब्देर्गुणितं विभक्तं शून्याब्धिभिस्तत् खलु भोग्यमानं विना प्रयासेन भवेद्दशायाः इति। अत्र ग्रन्थकारः कथयति अंशादिनक्षत्रशेषम् अर्थात् भोग्यं त्रिगुणं कृत्वा दशावर्षैः गुणनं विधाय 40 भागमाहरेत् तदा लब्धिः दशायाः भोग्यवर्षादयः भवति। अन्तर्दशासाधनस्य इतोप्येकः सुलभः प्रकारः विद्यते। तत् कथमिति अधुना पश्यामः। दशादशाघातभवस्य योऽङ्क आद्यः सधीरैस्त्रगुणो विधेयः तावन्मितास्युर्दिवसाश्च मासाः शेषाङ्कतुल्याः सुधियावगम्याः इति। यस्य ग्रहस्य महादशायाम् अन्तर्दशा ज्ञातव्या भवति तदा तयोः द्वयोः दशावर्षगुणो विधाय लब्धाङ्कसंख्यायाः आद्याङ्कस्य त्रिगुणेन दिनं भवति। शेषाङ्कसमानं मासो भवति। माससंख्या 12तः अधिकाश्चेत् 12 भागं कृत्वा लब्धिः वर्षं भवति। अत्र उदाहरणं बुधान्तर्दशायां शनेः अन्तरं ज्ञेयं। तदा तयोः अर्थात् बुधान्तर्दशायां शनेः अन्तरम् अत्र ज्ञेयं भवति। अतः बुधस्य
तथा शनेश्च तयोः इत्युक्ते बुधस्य तथा शनेश्च दशावर्षं परस्परं गुण्यम् अर्थात बुधस्य दशावर्षाणि 17 एवं शनेः दशावर्षाणि 19 एतयोः अत्र गुणनं कार्यं तदानीं या संख्या लभ्यते 23,300 संख्या अत्र लब्धा एतेषु प्रथमाङ्कः त्रिगुणीकृते नवलब्धिः इदं फलं दिनानि भवन्ति शेषः 32 मासाः अवशिष्टाः अर्थात् बुधमहादशायां शनेरन्तर्दशा वर्षद्वयम् 8 मासाः एवं 9 दिनानि भवन्ति एवं सर्वत्र अन्तर्दशां विजानीयात् सुलभावबोधार्थं चक्रम् अत्र दर्शितं वर्तते तद् अवलोकनीयम् पुनः अंतरादि साधनस्य अन्यः द्वितीयः प्रकारः अत्र आचार्यैः कथितः सः प्रकारः कथं भवति इति अधुना पश्यामः स्वैर्स्वैर्दशाब्दैर्गुणितं दशादि वर्षादिकं 20 युक्षतेन त्यजेच्च लब्धं हि निजान्तरान्तर्दशादिमानं कथितं मुनीन्द्रैः यस्य ग्रहस्य दशान्तर्दशा प्रत्यन्तर्दशादिषु अंतर्दशा प्रत्यन्तर्दशा सूक्ष्मदशादीनां साधनम् अपेक्षितं तस्य ग्रहस्य दशावर्षाणि तथा चिकीर्षितग्रहस्य दशावर्षाणि अंतर्दशामासाः प्रत्यन्तर्दशादिनम् इत्यादीन् एकीकृत्य 21 संख्यया भागेन अंतर्दशा प्रत्यन्तर्दशा इत्यादीनां मासाः दिनानि च भवन्ति इति अयं द्वितीयः प्रकारः पुनः अवरोहक्रमेण ध्रुवकवशाद् अंतरादेः साधनं कथमिति ग्रन्थान्तराद् आचार्यैः अत्र उद्धृतं भवति तत् कथमिति पश्यामः रामेर्हताश्चार्कमुखग्रहाणां दशाब्दकास्ते दिवसा भवन्ति दशासमानां खलु षष्ठभागः शुक्रस्य भुक्तिः सकलग्रहेषु दशेश्वरदिनैर्हीना शुक्रभुक्तिर्भषेच्छनेः सैव हीना दशानाथ दिनैश्चागो स्मृता हि सा इति पुनश्च कथ्यते रहिता चैव सा ज्ञेया चन्द्रजस्य तु तैर्दिनैः एवं हीना च सा ज्ञेया दशानाथादिनैर्गुरोः अगोस्त्रिभागं रविभुक्तिमाहुः शुक्रस्य चार्धं हिमगोर्भवेत्सा युता दशानाथ दिनेरवेस्तु भुक्तिर्भवेच्चैव कुजस्य केतोः इति एवं समस्तग्रहभुक्तयस्तु कार्या दिनेशादि खगेश्वराणां सूर्यादिग्रहाणां दशावर्षाणां त्रिगुणीकरणेन ध्रुवं भवति ध्रुवकग्रहस्य दशावर्षस्य षष्ठांशसमं शुक्रान्तर्दशा भवति शुक्रान्तर्दशायाः ध्रुवकरणेन शनेरन्तरं शनेरन्तरे ध्रुवकरणेन राहुअन्तरं राहुअन्तरात् बुधान्तरं बुधान्तरात् गुरुवन्तरं भवति राहोः अन्तर्दशायाः तृतीयांशः सूर्यान्तर्दशा भवति शुक्रान्तरसमं चन्द्रस्यान्तरं सूर्यान्तरे ध्रुवकयोजनेन केतुमङ्गलयोरन्तरं भवति इति अत्र ज्ञेयम् पुनः आरोहक्रमेण अंतरादि साधन विधिः कथमिति पश्यामः निग्धं त्रिभिः खलु खगस्य दशा प्रमाणं स्पष्टं भवेद् ध्रुवकसंज्ञकमन्तरार्थं दिग्भिरसैश्च गुणितं क्रमशो भवेतां स्पष्टेन्तरे हिमरुचो दिवसेश्वरस्य द्वयोर्युताविन्द्रगुरोः प्रमाणं ततो भवेयुर्ध्रुवकस्य योगात् बुधागुसौर्या स्फुजितां क्रमेणान्तराब्दमानानि परिस्फुटानि सूर्यान्तरे तद्ध्रुवकस्य योगात् भौमस्य केतोश्च परिस्फुटत्वं ज्ञेयं बुधैः सद्धिषणाधनाढ्यैः सज्ज्योतिषालोडन सुप्रवीणैः इति अत्यन्तं सुन्दरः अयं श्लोकः अत्र आचार्यैः इदं प्रतिपाद्यते यस्य महादशायां ग्रहाणाम् अन्तरं साधनीयं तादृशं त्रिगुणीकरणेन तस्य ध्रुवं भवति तं ध्रुवं क्रमेण गुणनेन चन्द्रसूर्योरन्तरं भवति एतयोरन्तर्दशानां योगस्य समानं गुरोः अन्तरं भवति गुरोरन्तरे वारं वारं ध्रुवकयोजनेन क्रमशः बुधशनि शुभान्तराणि भवन्ति
सूर्यान्तरे ध्रुवकदानेन मङ्गलकेत्वोः अन्तरं भवति इति ज्ञेयम्। पुनः अधुना प्रत्यन्तरस्य ध्रुवकज्ञानप्रकारं पश्यामः। महादशाधीश्वरवर्षघातः खवेदभक्तो दिवसादिकः स्यात् ध्रुवोनुत्पत्त्यन्तरके प्रसाद्यं पूर्वप्रकारेण दशाप्रमाणम् इति। अत्र इदं वर्णितं द्वयोः ग्रहयोः महादशवर्षसङ्ख्या परस्परगुणनेन 40 भागकरणेन च लब्धिः दिनानि प्रत्यन्तरसाधनाय ध्रुवकः भवति। ध्रुवकात् पूर्वविध्यनुसारेण प्रत्यन्तरदशायाः साधनं भवति। सूक्ष्मादेः ध्रुवानेन विधिः कथमिति चेत् उच्यते महादशादेर्नाथानां दशाब्दा गुणितामिथः खनागैः खनृपेर्भक्ता सूक्ष्मे प्राणे परिस्फुटौ ध्रुवौ भवेतां घट्यादि पलादौ सुधिया ततः प्रसाद्यं पूर्ववत् सर्वं प्रत्यन्तरदशादिकम् इति। दशान्तरदशा प्रत्यन्तरदशानां स्वामिनां महादशावर्षाणां परस्परं गुणं कृत्वा 80 भागमाद्रते उपदशा अर्थात् सूक्ष्मदशा आनयनस्य कृते घट्यादयः ध्रुवकं भवति। तथा अंतर्दशा प्रत्यंतरदशा उपदशानां स्वामिनां दशावर्षाणां परस्परं गुणनं कृत्वा 61 भागेन प्राणदशायाः ध्रुवकं भवति। तदनु पूर्वरीत्या सूक्ष्मदशा एवं प्राणदशायाः साधनं करणीयम्। अधुना विंशोत्तरदशायाः प्रत्येकं ग्रहस्य सूक्ष्मदशायाः ज्ञानं भवेत् इत्येवं प्रकारेण अत्र विंशोत्तरदशानयन प्रकारः एवं भुक्तभोग्यवर्षानयनम् एवञ्च अन्तर्दशासाधनं प्रत्यन्तर्दशासाधनादि क्रमः एतावत् वर्णितः। अधुना योगिनी दशानयनं कथ्यते। जन्मभं त्रियुतं तष्टमष्टभिः शेषतो दशा मंगलाद्या अब्दवृद्ध्या संकटाष्टौ समामता इति। पुनश्च आसामीशाः क्रमाच्चन्द्रभान्वीज्य कुजचन्द्रजाः मन्दास्फुजित संहिकेयाः विज्ञेया हौरिकोत्तमैः इति। अत्र ग्रन्थकारस्य अयमाशयः जन्मनक्षत्रस्य संख्यायां त्रयं संयोज्य अष्टभिः विभागः क्रियते तदा यद् अवशिष्यते तेन मंगलादि अष्टौ दशाः भवन्ति इति। तेन क्रमेण चंद्रमा सूर्यः बृहस्पतिः मंगलः बुधः शनिः शुक्रः राहुः केतुश्चेति स्वामिनः भवन्ति। स्पष्टज्ञानार्थं चक्रम् अत्र अवलोकनीयम्। अत्र पश्यन्तु फलके योगिनी दशाज्ञानचक्रं सम्यक् प्रदर्शितं वर्तते। एतस्य सम्यक् अभ्यासः करणीयः। पुनः अधुना योगिनी दशायाः अन्तर्दशाज्ञानं कथमिति पश्यामः। दशादशाहता कार्या शिवनेत्र विभाजिता लब्धं मासादिकं ज्ञेयं योगिन्याम् अन्तरं स्फुटम् इति। महादशावर्षस्य अन्तर्दशेशस्य वर्षैः गुणनं कृत्वा त्रिसंख्यातः विभज्य या संख्या लभ्यते सा मासादिविशिष्टान्तर्दशा भवति। सिद्धायां महादशायां मासादिविशिष्टान्तर्दशा भवति। एतदनन्तरं होरालग्नानयनं कथमिति निरूप्यते। द्विघ्नेष्टनाड्यः पञ्चाप्तो भंशेषञ्च फलीकृतं दशाप्तमंशास्ते योज्या रवौ होरोदयं भवेत् इति। इष्टघटीफलस्य द्वाभ्यां गुणनं कृत्वा पञ्चभागाः क्रियन्ते तदा लब्धिराशिः भवति। शेषस्य फलं कृत्वा दशेन सद्विभज्य लब्धि अंशाः लभ्यन्ते। यदि जन्मलग्नं विषमसंख्यकं स्यात् तर्हि राश्यादि सूर्ये भवति। यदि जन्मलग्नं समसंख्यकं स्यात् तर्हि राश्यादि जन्मलग्ने पूर्वलब्धिसंयोगेन स्पष्टं होरालग्नविशिष्टं भवति इति ज्ञेयम्। अधुना आयुर्दाय विचारं किञ्चित् पठामः। तत्र आदौ जैमिनी सूत्राधारेण आयुर्दाय आनयन प्रकारः कथमिति पठामः। लग्नेशरन्ध्रपत्योश्च
लग्नेन्द्वोर्लग्नहोरयोः सूत्राण्येवं प्रयुञ्जीयात् संवादादायुषं त्रये लग्ने वा मदने चंद्रे चिन्तयेल्लग्नचन्द्रतः अन्यथा शनिचन्द्राभ्यां चिन्तनीयं विचक्षणैः इति। अत्र लग्नेशाष्टमेषाभ्यां लग्नचन्द्राभ्यां लग्नं तथा होरालग्नस्य वक्ष्यमाणप्रकारेण आयुषः साधनं कर्तव्यं। द्वितीयप्रकारे यदि चन्द्रः लग्ने अथवा सप्तमे भवति चेत् लग्नचन्द्रमसोः अन्यः लग्ने सप्तमे च यदि न स्यात् शनिचन्द्राभ्याम् आयुस्साधनं कार्यम्। आयुर्ज्ञानप्रकारः अधुना निरूप्यते। चरे चरस्थिरद्वन्द्वाः स्थिरे द्वन्द्वचरस्थिराः द्वन्द्वे स्थिरोभयचराः दीर्घमध्याल्पकायुषः इति। याभ्यां द्वाभ्यां ग्रहाभ्यां विज्ञानमायुषः कार्यं तयोर्मध्ये यद्येकः चरराशौ अपरः परादि यस्यां कस्यचित् भवतु क्रमेण दीर्घमध्याल्पायुषो भवन्ति इति ज्ञेयम्। यदि एकः स्थिरराशौ द्वितीयः द्विस्वभावादि क्रमेण भवति तर्हि दीर्घमध्य अल्पायुषः भवन्ति इति ज्ञातव्यम्। यदि एकः द्विस्वभावे द्वितीय स्थिरादिस्वभावचरादिषु क्रमेण भवन्ति चेत् दीर्घमध्यमल्पायुषो भवन्ति। स्पष्टतायै अधोलिखितं चक्रमनुशीलयन्तु। अत्र पश्यन्तु, चरे लग्नेशः एवं चरे अष्टमेशश्चेत् दीर्घायुः, स्थिरे लग्नेशः द्विस्वभावे अष्टमेशश्चेत् दीर्घायुः, द्विस्वभावे लग्नेशः स्थिरे अष्टमेशश्चेत् दीर्घायुः भवति। पुनः चरे लग्नेशः स्थिरे अष्टमेशश्चेत् मध्यायुः, स्थिरे लग्नेशः चरे अष्टमेशश्चेत् मध्यायुः, द्विस्वभावे लग्नेशः द्विस्वभावेव अष्टमेशश्चेदपि मध्यायुः भवति इति ज्ञेयम्। पुनः अल्पायुः कथं भवति इति चेत् चरे लग्नेशः द्विस्वभावे अष्टमेशश्चेत् अल्पायुः, स्थिरे लग्नेशः स्थिरे एव अष्टमेशश्चेदपि अल्पायुः, द्विस्वभावे लग्नेशः चरे अष्टमेशश्चेदपि अल्पायुः भवति। आयुस्पष्टता प्रदर्शनप्रकारः। रसाङ्केर्गजाभ्रेन्दुभिः दीर्घमायुः कलौ सम्प्रदिष्टं चतुष्षष्टिबाह्यद्व्यशीतिः प्रमाणैर्मतं मध्यमायोर्नृणां वत्सरैः स्यात् तथा द्वित्रिषड्वह्निः शून्याब्धिवर्षैः भवेदल्पमायुर्नराणां युगान्ते इति अत्यन्तं सुन्दरम् अत्र आचार्यैः वर्णनं कृतं वर्तते। उपरि उक्तासु त्रिष्वपि रीतिषु प्रकारत्रयापेक्षया भिन्नं भिन्नम् आयुः प्राप्यते चेत् लग्नेन अथवा होरालग्नविचारेण प्राप्तस्यैव आयुषः ग्रहणं कुर्यात्। उदाहरणार्थं 96 अष्टोत्तरशतं 20+100 वर्षपरिमितः दीर्घायुः भवति। 32 एवं 37 40 वर्षपरिमितः अल्पायुः भवति। 64 द्विसप्ततिः 80 वर्षपरिमितः मध्यायुः भवति। यदि प्रकारत्रयेणापि दीर्घायुः प्राप्यते चेत् 21 वर्षाणि प्रकारद्वयेन प्राप्तौ अष्टोत्तरशतं वर्षाणि, एकेनैव प्रकारेण चेत् 96 वर्षाणि दीर्घायुः भवति। प्रकारत्रयेणापि अल्पायुषे प्राप्ते 32 वर्षाणि, प्रकारद्वये प्राप्ते 36 वर्षाणि, प्रकारेणैकेन 40 वत्सराः भवन्ति इति ज्ञेयम्। लग्ने शाष्टमेशसम्बन्धेन मध्यमायुः 40 वर्षाणि, लग्नचन्द्रशनिसम्बन्धेन जायमानः मध्यमायुर्योगः 270 वर्षाणि, लग्नहोरालग्नाभ्यां मध्यायुर्योगो भवति चेत् 64 वर्षाणि इति स्पष्टतया विज्ञातव्यम्। उपर्युक्तविधिना आयुर्दाय विधायकग्रहाणां निश्चये कृते यद्येकेनैव प्रकारेण साधनं कर्तव्यं चेत् द्वयोरपि योगकारकयोः ग्रहयोः अंशादिना योगं कृत्वा द्वयेन तद्विभज्य यद् लभ्यते तदंशादि इति मन्तव्यम्। एवं प्रकारेण यदि प्रकारद्वयेनैव आयुर्दायसिद्धौ चतुर्णामपि योगकारकानाम् अंशादीनां योगं कृत्वा भागचतुष्टये विभाजनं कृत्वा लब्धीनाम् अंशादीनां प्राप्तिः कार्या।
एवं यदि प्रकारत्रयेण आयुषः निर्णयः कृतश्चेत् षण्णामपि योगकर्तॄणां षड्भागेषु विभाजनं कृत्वा या लब्धिः भवति सैव आयुर्दायसाधनीभूता लब्धिः इति ज्ञातव्यम्। तदनन्तरं प्राप्तानाम् अंशादीनां योगप्राप्तौ 32, 36, 40 खण्डैः गुणनं कृत्वा 32 भागेन विभज्य यद् लब्धिवर्षादिकं भवति तेषाम् अल्पायुप्रकाशकत्वे अल्पायुषः प्राप्तखण्डानां ऋणीकरणेन आयुर्दायमानं भवति। एवमेव अन्ययोरपि ज्ञेयम्। केचिदन्यैः आचार्यैः 32, 64 एवं 96 इति रूपेण परिमाणं स्वीकृतं। तेन च आयुर्दायसाधनं कर्तव्यमिति ते मन्यन्ते। यथा 32 पूर्वमल्पायुर्मध्यमायुस्ततो भवेत्, 64 पुरस्तास्तु ततो दीर्घमुदारतं, पूर्णमादौ हानिरन्ते नूपातो मध्यतो भवेत्, राशिद्वयस्य योगाद्धि मंत्राणां स्पष्टमुच्यते इति। अतएव 32 रूपखण्डादारभ्य आयुषः साधनाय सारिणी अत्र प्रदर्श्यते, द्रष्टव्या। अधुना विषयसंग्रहं कुर्मः। अस्मिन् पाठे भवन्तः दशानयनप्रकारं ज्ञातवन्तः। तत्रापि विशिष्य विंशोत्तरीदशायाः आनयनं कथं कर्तव्यम् इति भवद्भिः सम्यक् ज्ञातं वर्तते। उदाहरणेनापि तदत्र सम्यक् दर्शितं। तदनन्तरं भुक्तभोग्यवर्षाणां साधनं कथमिति भवद्भिः ज्ञातं। तदनन्तरम् अन्तर्दशासाधनप्रकारः, प्रत्यन्तर्दशासाधनप्रकारश्च भवद्भिः अद्य अस्मिन् पाठे अधिगतः वर्तते। तदनन्तरम् अस्माभिः आयुर्दायस्यापि चर्चा अत्र विहिता। अत्र कथं पूर्णायुर्योगाः, मध्यायुर्योगाः, अल्पायुर्योगाश्च भवन्ति इति ग्रन्थकारोक्तरीत्या मया अत्र भवतां पुरस्तात् प्रतिपादितं। धन्यवादः।